Bhagavad Gita chapter 8 text 15। मां माम् उपेत्य उपेत्य मामुपेत्य मामुपेत्य पुनर् पुनर् जन्म जन्म पुनर्जन्म पुनर्जन्म मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म दुःखालयं दुःखालयम् अशाश्वतम् अशाश्वतं दुःखालयम् अशाश्वतं दुःखालयम् अशाश्वतं दुःखालयम् अशाश्वतं मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतम्। नाप्नुवन्ति नाप्नुवन्ति महात्मानः महात्मानः नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः संसिद्धिं संसिद्धिं परमां परमां गताः गताः संसिद्धिं परमां गता संसिद्धिं परमां गता संसिद्धिं परमां गता नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता। मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गता मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। हरे कृष्ण।